आपका शत्रु कंगाल हो जाएगा। धर्मशास्त्रों में भगवान गणेश जी को विघ्नहर्ता और सुख समृद्धि का दाता बताया गया है भक्तों। लेकिन गणेश जी विघ्न बाधा को दूर करने और सुख समृद्धि से परिपूर्ण उसी व्यक्ति को करते हैं जिन व्यक्तियों के अंदर ईर्ष्या, द्वेष, जलन जैसी भावनाएं नहीं होती हैं। हालांकि कुछ दुष्ट व्यक्तियों के अंदर इन सभी कुविचारों को रहते हुए भी सभी प्रकार की सुख सुविधाओं से लैस होते हैं, लेकिन वो दुष्ट व्यक्ति ज्यादा दिन तक सुख का आनंद नहीं ले पाएगा भक्तों। जिस दिन उसकी दुष्टता से तंग आकर कोई व्यक्ति उसके विचारों की छाया प्रति भगवान गणेश जी के समक्ष इस मंत्र के माध्यम से प्रस्तुत कर देंगे, उस दिन से वो दुष्ट व्यक्ति अपने कर्मों का फल भुगतने लगेगा और उसे कंगाल होते देर नहीं लगेगी भक्तों। अगर कोई दुष्ट शत्रु आपको बिना कसूर किए सताने का कार्य करता है, बेईमानी करके आपका बहुमूल्य चीज हड़प चुका है या हड़पने वाला है, आपके प्राण की आहुति लेना चाहता है, तो गणेश जी के इस मंत्र उच्चारण पाठ को श्रवण करके अपने शत्रुओं के सभी करतूतों को भगवान गणेश जी के समक्ष शीघ्र प्रस्तुत कर दें भक्तों। आप सही कर्म करते रहें और जब भी मौका मिले विघ्नहर्ता भगवान गणेश जी का ध्यान करते हुए जीवन भर सभी प्रकार के शत्रु बाधा से मुक्त रखने और सभी मनोकामनाओं को पूर्ण करने की विनती गणेश जी से करते हुए संख्या के अनुसार मंत्र उच्चारण पाठ को पूरा 108 बार जरूर सुने। गणेश जी आपके सभी शत्रुओं को कर्म फल देकर आपकी सभी मनोकामनाएं शीघ्र पूरी करेंगे भक्तों, क्योंकि गणेश जी का ये बहुत ही पावरफुल महामंत्र है। सच्ची श्रद्धा भाव से पूरा श्रवण करें। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वः तमः स्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वः तमः स्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वः तमः स्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वः तमः स्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वः तमः स्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वः तमः स्मृतेः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः।
ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः।
ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ
विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः।
ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः।
ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः।
ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः।
ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः।
ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ
गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः।
ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेतालग्रहभूतपिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः।
ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वः तमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वः तमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वः तमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वः तमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वः तमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वः तमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वः तमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वः तमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वः तमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ
विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। ॐ विघ्ननाशाय नमः। राक्षसासुरवेताल ग्रहभूत पिशाचतः आसां कुशधरः पातु रजः सत्त्वतमः स्मृतेः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यस्रच ग्रहदारान् सुतान् सखिन्। ॐ गणपतये शत्रुहन्ताय नमः। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को खुशहाल बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करते हुए भगवान पर भरोसा रखें और जब भी मौका मिले चिंता से मुक्त होकर इस मंत्र उच्चारण पाठ को पूरा जरूर सुनें। आपकी सभी मनोकामनाओं की पूर्ति जल्द होगी भक्तों।